नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अकुह विसर्जनीयानां कण्ठः इचु यशानां तालु ऋटु रषाणां मूर्धा लतु लसानां दन्ताः उपूपध्मानीयानाम् ओष्ठौ ञमङणनानां नासिका च एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिका अनुस्वारस्य। यत्नः द्विधा आभ्यन्तरः बाह्यश्च आभ्यन्तरप्रयत्नः पञ्चधा स्पृष्ट ईषत्स्पृष्ट ईषद्विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयतनं स्पर्शानाम् ईषत्स्पृष्टमन्तस्थानाम् ईषद्विवृतम् ऊष्मणां विवृतं स्वराणां ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं प्रक्रियादशायान्तु विवृतमेव। बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितश्चेति। खरः विवाराः श्वासाः अघोषाश्च हशः संवाराः नादाः घोषाश्च वर्गाणां प्रथम तृतीय पंचमाः यणश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः। कादयो मावसानाः स्पर्शाः यणः अन्तस्थाः शलः ऊष्माणः अचस्वराः ह्क ह्ख इति कखाभ्यां प्राग् अर्धविसर्गसदृशः जिह्वामूलीयः ह्प ह्फ इति पफाभ्यां प्राग् अर्धविसर्गसदृशः उपध्मानीयः अम् अह इति अचः परौ अनुस्वारविसर्गौ। अत्र एकः अंशः बहुभिः पृष्टः, तत्र स्पृष्टं प्रयतनं स्पर्शानाम् इति। वस्तुतः लघुकौमुद्याः गीता प्रेस् एडिशन् मध्ये तत्र प्रयत्नम् इत्येव मुद्रितमस्ति। तदाधारेणैव अस्माभिः यदा पूर्वं ध्वनिमुद्रणादिकं कृतं तत्र प्रयत्नं स्पर्शानाम् इत्यस्ति, किन्तु वस्तुतः तत्र टङ्कनदोषः इति अनन्तरं यदा परिशीलितं तदा अवगतम्। सिद्धान्तकौमुद्यां सृष्टं प्रयतनम् इत्येव अस्ति। लघुसिद्धान्तकौमुद्याः अपि भीमसेनशास्त्रिणां भैमी व्याख्या पुस्तके प्रयतनम् इत्येव अस्ति। प्रयत्न शब्दः अस्ति, किन्तु सः पुल्लिङ्गशब्दः। यदा नपुंसकलिङ्गे उच्यते तदा प्रयतनम् इत्येव वक्तव्यम् इति। अतः एव परिवर्तितम् अत्र। यद्यपि तत्र ध्वनिमुद्रणे तत्र प्रयत्नम् इत्यस्ति, कृपया प्रयतनम् इत्येव उच्चारणं कुर्वन्तु। गतवर्गेऽपि उक्तं, यदि शक्यते तत्र ध्वनिमुद्रणे अपि परिवर्तनं करिष्यामि। स्पृष्टं प्रयतनं स्पर्शानाम् इत्येव साधुवाक्यम्। लघुसिद्धान्तकौमुद्याः द्वितीयः अध्यायः अस्माभिः गतवर्गे आरब्धः। तत्र प्रथमवर्गे वर्णोत्पत्तिस्थानानां विषये ज्ञातवन्तः। एतानि स्थानानि भवन्ति। तत्र अकूह विसर्जनीयानाम् अकारः अकारस्य सर्वे प्रभेदाः कवर्गः कु चु टु तु पु इत्यनेन तत्तद्वर्गः उच्यते।
कथम् इति बहुभिः गतवर्गे पृष्टमस्ति। अस्य अध्यायस्य अन्ते ज्ञायते कथं कु इत्युक्ते कवर्गः इति। इदानीं तु कु इत्यनेन कवर्गः इति स्वीकृत्य अग्रे गच्छामः। हकारः विसर्गः एतेषां कण्ठः स्थानम्, इकारः चवर्गः यकारः शकारः एतेषां तालु स्थानम्, ऋकारः टवर्गः रेफः षकारः एतेषां मूर्धा स्थानम्, लकारः तवर्गः लकारः सकारः एतेषां दन्ताः, उकारः पवर्गः उपध्मानीयः। विसर्गाद् अनन्तरं यदा पकारः फकारो वा भवति तत्र रामः पठति तरुः फलति इति उच्चारणं क्रियते। सः वर्णः उपध्मानीयः इत्युच्यते। उपध्मानं नाम ओष्ठः इत्यर्थः। तत्र भवः उपध्मानीयः। एतेषां सर्वेषां स्थानम् ओष्ठौ। न्यामाङाणानानां वर्गपञ्चमाक्षराणां नासिका च तत्तद्वर्गस्य यत् स्थानं तदपि भवति, नासिका अपि भवति। नित्यं तेषाम् उच्चारणे उभयोः अपेक्षा अस्ति इत्यतः स्थानत्वेन उच्यते। स्वरेषु अपि ये अनुनासिकस्वराः तेषाम् उच्चारणे नासिकायाः पात्रमस्त्येव, तथापि सर्वत्र अकारस्य उच्चारणे नासिका नापेक्ष्यते। अनुनासिकप्रभेदस्यैव उच्चारणे नासिका अपेक्ष्यते, अतः तत्र नासिका स्थानत्वेन नोच्यते। न्यामाङाण इत्येतेषां तु सर्वदा द्वयमपि अपेक्ष्यते। न्यकारस्य तालु नासिका उभयोः अपेक्षा अस्ति। अतः स्थानम् इति पृच्छ्यते चेत् मकारस्य ओष्ठौ प्लस् नासिका इत्येव लेखनीयम्। एदैतोः कण्ठतालु एकारः ऐकारः एतयोः स्थानं कण्ठतालु। ओदौतोः कण्ठोष्ठम् ओकार औकारयोः स्थानं कण्ठोष्ठम्। वकारस्य व इति उच्चारणे दन्तोष्ठं दन्तैः ओष्ठस्य स्पर्शः भवति। जिह्वामूलीयस्य जिह्वामूलं नासिका अनुस्वारस्य अनुस्वारस्य उच्चारणे केवल नासिकायाः इति मुखस्य पिधानं कृत्वा नासिकया वायुः बहिर्निर्याति। इत्येवं स्थानानां विषये गतवर्गे ज्ञातवन्तः। तत्र केचन प्रश्नाः आसन्। बहुत्र उच्चारणविषये एव प्रश्नाः। तत्र अहं लिखामि चेत् किमपि न ज्ञायते इत्यतः किञ्चित् वक्तुम् इच्छामि। श ष एतयोः उच्चारणं समानरीत्या श्रूयते किल इति द्वित्रैः पृष्टं। समानरीत्या श्रूयते चेत् तत्र उच्चारणं सम्यक् न कृतम् इत्येव अर्थः। स्पष्टः भेदः अस्ति उभयोः उच्चारणे। विशेषः श ष शिष्टाः विशति कर्षति उभयत्रापि स्पष्टः उच्चारणभेदः अस्ति। अस्माकम् उच्चारणे सः भेदः यथा ज्ञायेत तथा अस्माभिः उच्चारणं करणीयं भवति। कदाचित् बहूनां तु वस्तुतः सकारे श ष स सर्वं सकारवदेव उच्चारणं क्रियते। ते सर्वे उच्चारणदोषाः। श ष उभयोः उच्चारणे स्पष्टः भेदः अस्ति। विशिष्य कुत्रापि वैदिकानाम् उच्चारणं शृण्वन्ति चेत् तत्र स्पष्टं ज्ञायते, द्रष्टव्यमेव नास्ति। श्रवणेनैव सः कः शकारः शकारः वा षकारः वा इति ज्ञायते। अत्रापि कैश्चित् पृष्टमासीत्। हकारः विसर्गः जिह्वामूलीयः उपध्मानीयः एतेषामपि सर्वेषाम् उच्चारणे भेदः अस्ति। सूक्ष्मः एव भेदः किन्तु अस्ति। यथा वृत्रहन् ह इति उच्चारणे सः हकारः। वृत्रः करोति इत्यत्र जिह्वामूलीयः। वृत्रः पठति इत्यत्र उपध्मानीयः। तत्र अह् इत्यत्र भेदः अस्ति। अत एव तेषां स्थानमपि भिन्नमेव दीयते। केवलं वृत्रः इत्युक्ते वृत्रः
इत्युक्ते तत्रापि भेदः अस्ति। सर्वे सूक्ष्मभेदाः किन्तु निश्चयेन ज्ञातव्याः। विशिष्य यदा वयं शास्त्रं पठामः एवं सर्वमपि विभज्य विभज्य पठामः, तत्र प्रयत्नः विधेयः, प्रयत्नेन तत्र भेदः सिद्ध्यति। ऋकारस्य रेफस्य उच्चारणविषये अपि बहूनां सन्देहः भवति। तत्र सन्देहस्य मूलमपि अस्ति, यतोहि ऋकारः शुद्धः स्वरः न, तत्र रेफस्य अंशः अस्त्येव, शास्त्रेणापि अङ्गीक्रियते। व्यञ्जनस्य स्वरस्य च मिश्रणं भवति, अतः केवलम् एतयोः वर्णयोः उच्चारणे कदाचित् भेदः न ज्ञायते, किन्तु यत्र पदम् अस्ति यथा कृष्णः इति, तत्र कृष्णः इति न, कृष्णः इति न, एतत् उच्चारणं कर्तुमेव न शक्यते। यथा वयं वर्षति इत्यत्र ऋष एतयोः संयोगः अस्ति, कृष्णः इत्यत्र ऋष इत्यस्ति, तत्र स्पष्टं भेदः अस्ति। अपि च यत्र स्वरः अस्ति तत्र स्वरस्य दीर्घः प्लुतः इत्यादि कर्तुं शक्यते, व्यञ्जनस्य न शक्यते। अतः तत्रापि कश्चित् स्वरः अस्ति। तत्र भाष्ये अन्येषु ग्रन्थेषु बहुधा तत्र विचारः कृतः अस्ति। यथा नरसिंहः भवति, नरस्यापि अंशः सिंहस्यापि अंशः पृथक् कर्तुं न शक्नुमः। एवमेव तत्र कः स्वरस्य भागः कः व्यञ्जनस्य भागः इति पृथक् कर्तुं न शक्यते, किन्तु स्वरधर्माः बहवः सन्ति ऋकारे, समानरीत्या लकारे अपि। केवलं लकारः अस्ति, लकारः अस्ति, यथा क्लृप्तम् इति पदमस्ति, लप इति तत्र उच्चारणं, केवलं लप एतयोः, यथा कल्प इत्यत्र लप लकार पकारयोः संयोगः यः अस्ति तस्य उच्चारणं भिन्नं। क्लृप्त तत्र प्लुतः अपि कर्तुं शक्यते, क्लृप्त इति, तत्र कस्य प्लुतः क्रियते, न तु लकारस्य। अत्र उ इति कश्चित् भागः अस्ति, स एव स्वरांशः, तस्य दीर्घः कर्तुं शक्यते प्लुतः। दीर्घस्य लकारस्य संस्कृतभाषायां प्रयोगः नास्ति, प्लुतः कर्तुं शक्यते। अतः उभयत्रापि भेदः अस्ति, उच्चारणद्वारा ज्ञातुं शक्यते। विसर्गस्य उच्चारणे अपरः एकः विशेषः अस्ति। विसर्गात् पूर्वं यः स्वरः भवति तस्य स्वरस्य किञ्चित् छाया इव विसर्गस्य उपरि भवति। विसर्गस्य उच्चारणं सर्वत्र समानरीत्या न भवति किल। रामः इत्युक्ते हरिः इत्यत्र विसर्गे इकारस्य कश्चिदंशः अस्ति, तत्र हरि हि इति उच्चारणं न, हकार इकार उच्चारणं न, किन्तु तत्र विसर्गे इकारस्य कश्चिदंशः भवति। एवं गुरुः इत्युक्ते तत्र विसर्गे उकारस्य अंशः अस्ति। हरेः, शम्भोः, गौः, तैः सर्वत्रापि विसर्गे पूर्वतनस्वरस्य ईषदंशस्य प्रभावः अस्ति, अतः विसर्गस्य उच्चारणं तत्तद्रीत्या पृथक् एव करणीयं भवति। लकार लकारयोः विषये कैश्चित् पृष्टम्। अत्र अकुहविसर्जनीयानां कण्ठः इत्यादिषु लकारस्य विषये किमपि न उक्तमस्ति, यतोहि लकारः वैदिकसंस्कृते एव प्रयुज्यते, लौकिकभाषायां प्रयोगः नास्ति। लकारस्य स्थानं मूर्धा भवति। वस्तुतः वेदेषु पश्यामः चेत् तत्र ड इत्यस्य स्थाने आदेशत्वेन सः वर्णः प्रयुज्यते, तत् समानरीत्या तत्र ळ इत्यत्र मूर्धा स्थानं, किन्तु संस्कृते सामान्यतः लौकिकभाषायां सः वर्णः नास्ति। मङ्गलं, मुरली इत्यादिषु लकारः एव, यद्यपि प्रादेशिकभाषासु कदाचित् ळकारः तत्र तेषां शब्दानाम् उच्चारणे श्रूयते, संस्कृते तु तत्र लकारः एव, ळकारः नास्ति। अन्यः कश्चित् प्रश्नः आसीत्, ये
एतयोः उच्चारणे कः भेदः इति अद्यतनवर्गे अग्रिमवर्गे वयं पश्यामः। विशिष्य अद्यतनवर्गे एव तत्र प्रयत्नभेदः अस्ति, उच्चारणभेदः अपि अस्ति। ये इत्यत्र ए इत्यत्र भेदः अस्ति। तत् कथं भवति इति अद्यतनवर्गे वयं जानीमः। अन्यः कश्चित् अंशः गतवर्गे पृष्टः। अस्यां पङ्क्तौ उच्चारणस्थानदृष्ट्या कः विशेषः अस्ति इति तत्र बहुभिः गणे चर्चा अपि कृता इति मन्ये। इयं पङ्क्तिः महाकवेः दण्डिनः दशकुमारचरितम् इत्याख्यं यद् गद्यकाव्यं ततः स्वीकृतं। दशकुमारचरितम् इति संस्कृतस्य गद्यकाव्येषु बहु प्रसिद्धमस्ति। तत्र दशकुमाराः, राजवाहनः इति कश्चित् राजपुत्रः अस्ति, तस्य मित्राणि अन्ये कुमाराः भवन्ति। ते सर्वे कदाचित् कुत्रचित् गच्छन्ति, तत्र तेषां पृथक् पृथक् कथञ्चित् राजवाहनः अन्यत्र गच्छति, तस्य अन्वेषणे अन्ये सर्वेपि भिन्न भिन्न प्रदेशं गच्छन्ति। प्रत्यागत्य सर्वेपि स्वं स्वं चरितं वदन्ति। अत एव तस्य दशकुमारचरितम् इति नाम। दशानां कुमाराणां चरितं तत्र उच्यते। तत्र कश्चित् बहु विशिष्टः अंशः अस्ति। तत्र सप्तमोच्छ्वासः मन्त्रगुप्तचरितम् इत्युच्यते। मन्त्रगुप्तः इति कस्यचित् कुमारस्य नाम। सः प्रत्यागत्य स्वस्य कथां वदति। एड्वेञ्चर् इति प्रत्येकं तथा भवति। अतः निरोष्ठ्यभागः सः बहु प्रसिद्धः संस्कृतसाहित्ये। पूर्णः उच्छ्वासः, उच्छ्वासः इत्युक्ते गद्यकाव्यस्य छेदः, चाप्टर्। सो पूर्णः उच्छ्वासः तत्र दण्डिना ओष्ठ्यवर्णानाम् उपयोगं विना एव कृतः अस्ति। दट् होल् थिङ्ग् तत्र सः केवलं किं चमत्कारार्थं न कृतवान्, तत्र कथायामपि सः योजितवान्। तस्य मन्त्रगुप्तस्य ओष्ठयोः कश्चित् व्रणः जातः। अतः सः ओष्ठौ मिलित्वा तस्य उच्चारणं कर्तुं तस्य क्लेशः भवति इति व्याजेन सः पूर्णः उच्छ्वासः ओष्ठवर्णान् विना तत्र दण्डिना लिखितः अस्ति। बहु सम्यक् अस्ति। इट् इस् नाट् जस्ट् one sentence. So that whole uchvasa, it goes for around 15 pages. So more than 300 lines, where they're all long lines. You can see this is one sentence. So it is in the typical shaili of a gadya kavya, kintu tatra oshthavarnasya oshtyanam varnanam prayogah nasti. Atra ante maya makarah dattah, vastutah tatra agre sandhih bhavati. रटितं तत्र इति अग्रे तकारः वा ककारो वा अस्ति इत्यतः तत्र अत्रापि सन्धिः भवति इत्यतः तत्रापि मकारः नास्ति, कुत्रापि ओष्ठ्यवर्णः नास्ति इति। उच्चारणं कुर्मः चेदेव तत्र ज्ञायते. You don't have to bring your lips together, press your lips to pronounce any of this letter. So जगति च कालरात्रि शिखण्डजालकान्धकारे चरितरक्षसि क्षरितनिहारे निजनिलय निलीन निःशेष जने नितांत शीते निशीथे घनतर शाखि शिखांतराल निर्ह्रादि नेत्रनिंसिनीन् निद्रान् निगृह्णत् कर्णदेशं गतं कथं खलेनानेन दग्धसिद्धेन रिरंसा काले निदेशन् दित्सता जन एष रागेण अनर्गलेनार्दित इत्यखिलीकृतः क्रियेतास्याणकनरेन्द्रस्य केनचिदनन्तशक्तिना सिद्ध्यन्तराय इति किङ्करस्य किङ्कर्याश्चातिकातरं रटितम्. And it goes on. Okay, it's just a एतादृशानि बहूनि विशिष्टानि काव्यानि अस्माकं वाङ्मये सन्ति. तत्र यदि कश्चित् प्रयत्नः कृतः तर्हि ज्ञातः स्यात्, किन्तु बहु प्रसिद्धः अपि अस्ति अयं भागः काव्यस्य.